श्रीकृष्णप्रेमि महाप्रभुना विरचितायां श्रीकृष्णभक्तिरसोदयं सप्तमः तत्त्ववर्णना। अथ वक्ष्यामि विशदं वर्णनं बन्धमोक्षयोः। अग्राह्यमपि कृष्णस्य कृपया पण्डितोऽप्यहं। पुरुषे बुद्धिसंयोगात् संकल्पो हृदि सम्भवेत्। संकल्पाज्जयते कामः, कामाद् विस्मरति प्रभुं। कृष्णविस्मरणं बन्धो मोक्ष कृष्णनुचिन्तनं। कामोदायाद् हृदये कृष्णं विस्मरति स्वयं। कृष्णं विस्मृत्य संसारे भ्रमन्तं मायया क्वचित्। आत्मानं स्मारयन् पाति कृष्णो राधा प्रचोदितः। कामान् हित्वा शनैः कृष्ण स्मरणात् साधु संकजात्। अप्राकृतं स्वस्वरूपं कृष्णार्हमनुविन्दति। देहादयो ह्यात्मनस्तु संयोगचिन्मया इव। विभान्ति तेभ्यः स्व आत्मानं भावयेत् सर्वदा पृथक्। न मे जरा न मृत्युर्वा न सुखं दुःखमेव च। कृष्णांशभूतोऽहमात्मा सच्चिदानन्दलक्षणः। कृष्णांशं भूतमात्मानं गोपीभावेन चिन्तयन् प्राप्नुयात् परमानन्दं। तस्य दास्यं सुदुर्लभम्। हृदये यस्य कामोऽस्ति तस्य धूरतरो हरिः। श्रीमद्भागवतेनैव नूनं कामो विनश्यति। कृष्णमात्मस्थितमपि न हि जानात्य विद्यया। श्रीगुरो करुणालेशात् कृष्णं जानाति चात्मनि। सप्तमः परिच्छेदः समाप्ता।